येनाक्षरसमाम्नायमधिगम्य महेश्वरात् कृत्स्नं व्याकरणं प्रोक्तं तस्मै पाणिनये नमः। वाक्यकारं वररुचिं भाष्यकारं पतञ्जलिं पाणिनिं सूत्रकारं च प्रणतोऽस्मि मुनित्रयं नमस्कृत्य तदुक्तिः परिभाव्य च वैयाकरणसिद्धान्तकौमुदीयं विरच्यते। जीविकार्थे चापण्ये इति सूत्रपर्यन्तम् अस्माकम् अध्ययनम् अभवत्। तत्र सूत्रसङ्ख्या 2054। जीविकार्थासु देवप्रकृतिगच्छितम् अपण्येकिं हस्तिकान् विक्रीणीते इति तावत्पर्यन्तम् अस्माकम् अध्ययनं जातम्। तदनन्तरम् अग्रे अस्ति अग्रिमं सूत्रं देवपथादिभ्यश्च इति अग्रिमं सूत्रम्। देवपथादिभ्यः च इति द्विपदं सूत्रम्। इवे प्रतिकृतौ इति अनुवर्तते। अत्र कन् इति अनुवर्तते, लुप् इति अनुवर्तते। लुप् विधायकं सूत्रं तद्धिताः ज्ञाप्रातिपदिकादि इत्यादि अधिकाराः। कन् इत्यस्य लुप् लोप विधायकं सूत्रमस्ति एतत्। कुत्र इति देवपथादिभ्यश्च इति तत्र उक्तमस्ति। देवपथादिभ्यश्च इति एकनिमेषः तत्र गणपाठे अस्ति तस्य देवपथ, हंसपथ, वारिपथ इति सर्वं पथ इति बहुधा शब्दाः सन्ति। रथपथ, तदनन्तरं स्थालपथ, करिपथ, अजपथ, राजपथ, शतपथ, शङ्खपथ, सिन्धुपथ इत्यादि शब्दाः सन्ति। गणः देवपथादिगणः तस्मिन् गणे ये शब्दाः भवन्ति तेभ्यः इत्यर्थः। कनो लुप् स्यात् देवपथादिगणपठितशब्देभ्यः, देवगणादि पठितशब्देभ्यः इवार्थं प्रतिकृति इत्यर्थे यः कन् प्रत्ययः विधीयते तस्य कन् प्रत्ययस्य लुप् स्यात् इत्यर्थः। लुप् लोपः स्यात् इत्यर्थः। देवपथादिगण पूर्वोक्तविषयः समानः एव। अत्र गणपाठः अस्ति इति भेदः। अत्र गणभेदः अस्ति। अत्र गणे ये शब्दाः भवन्ति तेभ्यः अपि एवं भवति इत्यर्थः। तत्र देवपथ इति यदा तादृश आकृति निर्माणं करोति देवानां मार्गः देवपथम् अस्ति, देवपथः अस्ति, देवानां पन्थाः देवपथः तत्प्रतिकृतिः इत्यर्थे कन् प्रत्ययः भवति। तस्य कन् प्रत्ययस्य लुप् लोपः भवति इति एतस्य आशयः। सूत्रार्थः तु स्पष्टः। देवपथादिभ्यः कनः लुप् स्यात् इत्यर्थः। इवे प्रतिकृति इति विहितस्य देवपथादिभ्यः परस्य कनः लुप् स्यात् इति यावत् इति मनोरमायां सूत्रार्थः दत्तः अस्ति। तत्र पश्यतु मनोरमायां तत्र तस्मिन् विषये अस्ति शेष इवे प्रतिकृतौ इति विहितस्य देवपदादिभ्यः परस्य कनः लुप् स्यात् इति यावत् इत्यर्थः। इवे प्रतिकृतौ इति विहितस्य देवपथादिभ्यः परस्य कनः लुप् स्यात् इति तत्र सूत्रार्थः अस्ति। तावदेव अस्ति। देवानां पन्थाः देवपथः तत्प्रतिकृतिरित्यर्थः। इवे प्रतिकृतौ इति कनः लुप् एवं हंसपथः इति। तर्हि तत्र शब्दद्वयं तत्र दत्तमस्ति। एकं तु देवपथः इति शब्दः, अपरं तु हंसपथः इति शब्दः। एवं शब्दद्वयं तत्र अस्ति। देवपथः इत्यत्र देवपथ शब्दात् तस्य प्रतिकृति इत्यर्थे कन् प्रत्ययः भवति। तत्र कन् प्रत्ययस्य लुप् लोपः भवति। तर्हि देवपथ इति शब्दः भवति।
तदनन्तरं हंस हंसानां पन्थाः हंसपथः हंसानां पन्थाः हंसपथः ततः कन् प्रत्ययः भवति एवं पुनः तर्हि हंसपथ कन् कन् प्रत्ययस्य अस्मिन् गणे एव हंसपथ शब्दः अपि अस्ति तेन कारणेन देवपथादिभ्यश्च इति सूत्रेण तस्यापि कन् प्रत्ययस्य लुप् लोपः भवति तर्हि हंसपथ इति तत्र अर्थः भवति एवं तत्र एकविषयं मनोरमायां तत्र अर्चासु पूजनार्थासु चित्रकर्मध्वजेषु च इवे प्रतिकृतौ लोपः कनो देवपथादिषु इति तत्र नियमः कुत्र कुत्र लोपः भवति अत्र वृत्तिग्रन्थे तथा दृश्यते अर्चासु अर्चा पूजनं चित्रकर्म तथा ध्वजार्थं च कन् प्रत्ययस्य लोपः भवति इति एवं तत्र कुत्र कुत्र अर्चा पूजनं चित्रकर्म तथा ध्वज चित्रकर्म ध्वजेषु च कन् प्रत्ययस्य इवे प्रतिकृतौ लोपः कनो देवपथादिषु यदा यदा तत्र देवायतनं भवति गृहेषु यदा देवस्थानं भवति तत्र पूजनार्थं वयं यत् प्रतिमां स्थापयामः तेषामपि देवपथगणे तत्र उल्लेखः अस्ति इति कृत्वा तत्रापि कन् इत्यस्य लोपः भवति यदा शिवस्य प्रतिकृतिः भवति यदा भवतां गृहे मन्दिरं भवति तत्र शिवस्य प्रतिकृतिः भवति चेत् शिवः इत्येव उच्यते विष्णुः इत्येव उच्यते तत्र कन् प्रत्ययः भवति प्रतिकृतिः इत्यर्थे परन्तु तस्य लोपः भवति तत्र तस्मात् शिवः इत्येव उच्यते शङ्करः इत्येव उच्यते प्रतिकृतिः अस्ति चेदपि अन्यत्र तु तथा वक्तुं न शक्यते कः भवति अनन्तरम् एवमेव चित्रकर्मणः विषये अपि ध्वजविषये अपि भवतु तत्र एतत् सर्वत्र यत्र यत्र यदा यदा कस्यापि ध्वजः भवति राजानः सन्ति तेषां ध्वजेषु भिन्न भिन्न चिह्नानि भवन्ति यदा सिंहध्वजः भवति कश्चन तर्हि सिंहः इत्युच्यते तत्र प्रतिकृतिः भवति तस्मिन् सिंहस्य परन्तु सिंहः इत्युच्येव सिंहः कः इति प्रयोगः न भवति तत्र कणः कन् प्रत्ययस्य लुप् लोपः भवति एवमेव चित्रकर्मणि अपि एवमेवं भवति इति एतस्य अर्चाः प्रतिमाः पूजार्थासु तासु चित्रकर्मसु ध्वजेषु देवपथादिगणपठितेषु इवे प्रतिकृतौ इति विहितस्य कणः लुप् इत्यर्थः एतत् सर्वं मनोरमायाम् अस्ति भवन्तः तत् पठितुं शक्नुवन्ति इतः आरभ्य सः विषयः अस्ति पश्यतु यदा शिवो विष्णु चित्रकर्मसु यथा रावणः कुम्भकर्णः इन्द्रजित् इत्यादि एतेषां चित्रकर्माणि भवन्ति यदा रावणस्य चित्रं करोति कुम्भकर्णस्य चित्रं करोति ते तु पूजायाः पात्रं न भवति ते तु रावणकुम्भकर्णादयः तु पूजास्थाने तु न भवति तेन कारणेन चित्रकर्म भवति यदि रावणस्य चित्रं करोति कुम्भकर्णस्य चित्रं करोति प्रतिकृति करोति तर्हि तत्सर्वं वस्तुतः किं भवति तत्रापि कन् प्रत्ययः भवितुमर्हति भवति परन्तु तत्र किं भवति लुप् लोपः भवति तर्हि रावणस्य प्रतिकृतिः अपि रावण इत्येव उच्यते कुम्भकर्णस्य प्रतिकृतिः अपि कुम्भकर्ण इत्येव उच्येत इति ध्वजेषु अपि तद् कपिः गरुडः वृषभः इत्यादि इत्यादि तत्र भवन्ति तर्हि तद् सा कारिका वृत्तिग्रन्थस्य कारिका अस्ति एकवारं स्मरति चेत् अग्रे लाभाय भवति अर्चासु पूजार्थासु चित्रकर्मध्वजेषु च इवे प्रतिकृतौ लोप कनो देवपथादिषु इति अर्चासु पूजनार्थासु अनन्तरं चित्रकर्म ध्वजेषु देवपथादिषु इवे प्रतिकृतौ कणः लोपः स्यात् इति तस्य कारिकायाः अर्थः तद् अग्रे स्मरणे स्थापयति चेत् तत्र सरलं भवति तावदेव अस्ति तत्र वक्तुं देवपथादिभ्यश्च इति सूत्रे वस्तेर्ढञ् इति अग्रिमं सूत्रं ढञ् प्रत्ययविधायकं सूत्रम् इवे इति अनुवर्तते वस्तेः ढञ् वस्ति इति तत्र वस्तिः इव इति नाभिप्रदेशः भवति नाभिप्रदेशस्य अधोभागे यद् वस्त्रं यानि वस्त्राणि धरन्ति तत् सर्वं वस्ति इति उच्यते तत्र सूत्रार्थः तु एवमस्ति संज्ञा
किमस्ति इव इति अनुवर्तते एव प्रतिकृतौ इति निवृत्तम् अत्र प्रतिकृतौ इति अनुवर्तिः न भवति इव इति अनुवर्तते स्वरितप्रतिज्ञा अस्ति तत्र स्वरितप्रतिज्ञा अस्ति इवे प्रतिकृतौ इति अस्ति परन्तु स्वरितप्रतिज्ञा अस्ति इति कृत्वा तत्र किं भवति इव इवे इति अनुवर्तते तत्र प्रतिकृतौ इत्यस्य अनुवृत्ति अत्र नास्ति तदेव अस्वरितत्वात् इति भावः इति मनोरमायां दत्तं यत्र स्वरित तत्र एवम् उक्तं संज्ञायां च इत्यादि पूर्वसूत्रेषु क्वापि प्रतिकृतौ इत्यस्य अनिवृत्तेः न लुब्धिषु अस्तु वस्तिः नाभेरधो द्वयोः इति अमरः वस्ति इत्युक्ते नाभेः अधो द्वयोः इति अमरः तर्हि तत्र एवमस्ति वस्ति शब्दात् उपमानार्थं यत्र द्योतितं भवति तत्र ठञ् प्रत्ययः भवति इत्यर्थः ठञ् प्रत्ययः उपमानं यत्र भवति यदा यदा वयं वदामः यदा यदा नाभेः अधः यद् वस्त्रं धरति तादृशं वस्त्रं तादृशम् इति यदि उपमानं करोति तर्हि एवम् अर्थः भवति वस्तिः इव इत्यर्थे वस्तिः इव इत्यर्थे ठञ् प्रत्ययः भवति वस्तिः इव इत्यर्थे ठञ् प्रत्ययः भवति वस्तिः इव इत्यर्थे ठञ् प्रत्ययः तर्हि रूपं किं भवति वास्तेयम् इति वस्तिः इव इति वास्तेयम् तत्र एवमस्ति वस्तिशब्दः वस्तिशब्दात् ठञ् प्रत्ययः ठञ् प्रत्ययस्य ए आदेशः वस्ति एय इकारस्य लोपः तर्हि वस्त एय वस्तेय इति रूपं भवति वस्तेय वस्तेय इति रूपं भवति वस्तेयम् इति तत्र वस्तेयं तत्र आदिवृद्धि ठञ् अस्ति खलु ठञ् अस्ति इति नित् आदिवृद्धि भवति वास्तेयम् इति रूपं भवति वास्तेयम् इति रूपं भवति नित् अस्ति इति ठिष्ठाणञ् इति सूत्रेण तत्र स्त्रीत्वविवक्षायां वास्तेयी इति रूपं भवति नीष् प्रत्ययः ठिष्ठाणञ् इति सूत्रेण नीप् प्रत्ययः भवति नीप् प्रत्ययः भूत्वा वास्थेयी इति रूपं भवति तत्र इति रूपद्वयं तत्र एवं वास्थेयं वास्थेयी इति रूपद्वयं तावदेव अस्ति तस्मिन् विषये शिलायाः ढः इति अग्रिमं सूत्रं शिलायाः ढः शिलायाः ढः इति अग्रिमं सूत्रं शिलेव शिला तत्रापि उपमानार्थे अस्ति शिलायाः ढः इवे इति अनुवर्तते इवे इति अनुवर्तते तद्धिताः प्रातिपदिक इत्यादि सर्वं यथा पूर्वं भवति तत्र एवमस्ति शिला इति शब्दात् इवार्थे ठप् प्रत्ययः स्यात् इत्यर्थः शिला शिला इति शब्दात् शिलेव इति इव इत्यर्थे यदा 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 दध्यादीनां वयं विशेषणं कुर्मः एवं पश्यतु यदा वयं गृहे दधिं कुर्मः तत्र दधि कुर्मः तत्र वयं पश्यामः यदा वयं वदामः खलु तत्र किं अरे पत्थर के जैसे हो गया इति तदा तादृश जलरहितं तत् तावत् गाढा तदा भवति इत्यर्थे वयं प्रयोगं वदामः अरे जलं पूर्णं तद् एवं गाढा दहि इत्यर्थे वयं प्रयोगं कुर्मः न तादृशसन्दर्भे एतद् विशेषणरूपेण शिलेव यदा शिलेयम् इति प्रयोगः भवति शिलेयं दधि इत्युक्ते शिला इव इति अर्थात् तावत् कठिनम् इति अथवा किं वदामः तस्य कीदृशशब्दः अहं न जानामि हिन्दी भाषायां अस्तु
मम आशयं तु आशयः तु अवगतः स्यात्। तादृशार्थे तस्य प्रयोगः भवति। तर्हि पश्यतु तत्र शिला इव इत्यर्थे शिलाशब्दात् अनेन सूत्रेण ढ प्रत्ययः भवति। एय आदेशः भवति। शिलेयं ढ प्रत्ययः भवति चेत् शिलेयम् इति रूपं भवति। शिला शिलाढ शिलाढ शिलाएय शिलेय। कुत्रचित् एवमस्ति, एतद् वस्तुतः सर्वैः अङ्गीकृतः विषयः नास्ति, तथापि केचन आचार्याणां मते तत्र एवं तत्र योगविभागः अस्ति इति केचन आचार्याः वदन्ति। तत्र योगविभागः अस्ति इति कृत्वा तत्र शिलायाः इति एकः योगः, ठ इति अपरः योगः। तर्हि शिलायाः इति योगे ठञ् इति अनुवर्तते। शिलायाः इति योगे ठञ् इति अनुवृत्तिं कृत्वा तत्र विकल्पेन ठञ् प्रत्ययः अपि भवति इति कुत्रचित् केषाञ्चन आचार्याणां मतं। सर्वेषां न इति तदेव उक्तं, योगविभागात् ठञ् इति एके। योगविभागात् ठञ् अपि इति एके। एके इति यत्र दृश्यते तत्र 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 एवम् अस्माभिः अवगन्तव्यं, केषाञ्चन पाक्षिकः विषयः एषः, केषाञ्चन आचार्याणां मतं, सर्वेषां न। सामान्यतः एष केषाञ्चित् वृत्तिग्रन्थे स्यात् कदाचित्। केषाञ्चन वृत्तिकाराणां मतमस्ति एतत्। तर्हि तत्र एवमस्ति, योगविभागः क्रियते चेत् शिलायाः इति एकः योगः भवति। शिलायाः इति एकः योगः भवति। तत्र ठञ् इति पूर्वसूत्रात् अनुवर्तते। तर्हि शिलायाः ठञ् अपि भवति इत्यर्थः। शिलायाः ठञ् अपि भवति। ठञ् भवति, भेदः नाम आदिवृद्धिः भवति। ठञ् प्रत्ययः ठ प्रत्ययः भवति, भेदः कः? ठ प्रत्ययः भवति चेत् आदिवृद्धिः नास्ति, शिलेयम् इति भवति। ठञ् प्रत्ययः भवति चेत् आदिवृद्धिः भवति, शैलेयम् इति रूपं भवति। कारणं नित् अस्ति, नित् अस्ति, नित् अस्ति इति कृत्वा आदिवृद्धिः भवति, शैलेयम् इति रूपं भवति, शैलेयम्। अग्रिमं सूत्रं शाखादिभ्यो यः इति अग्रिमं सूत्रं। शाखादिभ्यो यः गणः अस्ति, गणपाठः द्रष्टव्यः भवति। तत्र शाखा, मुख, जघन, शृङ्ग, मेघ, अभ्र, चरण, स्कन्ध, स्कन्द इत्यादि उरस् इत्यादि शब्दाः भवन्ति तत्र शाखादि गणे। तत्र शाखादिगणपठितशब्देभ्यः शाखादिगणपठितशब्देभ्यः किं भवितुमर्हति? तत्र यः प्रत्ययः भवति। यः प्रत्ययः उपमानार्थे इव इव इति, अत्रापि विषयः इव इति अस्ति। इव इत्यर्थे इव इति अनुवर्तते, इवे इति अनुवर्तते, तद्धिताः इत्यादि यथा पूर्वं भवति। शाखादिगणपठितशब्देभ्यः तत्र किं भवति? इवे इत्यर्थे कः प्रत्ययः भवति? य प्रत्ययः भवति इत्यर्थः। य प्रत्ययः भवति, य प्रत्ययः भवति। शाखादिगणपठितशब्देभ्यः इवार्थे य प्रत्ययः स्यात् इति सूत्रार्थः। शाखादिगणपठितशब्देभ्यः इवार्थे य प्रत्ययः स्यात् इति सूत्रार्थः। उदाहरणं शाखा इव इत्यर्थे शाख्यः इति उदाहरणं। शाख्यः, शाखाया, शाखा या, आकारस्य लोपः, आकारस्य लोपः, तर्हि शाखया, शाख्य, शाख्य, शाखा इव शाख्य,
तदनन्तरम् अपरः शब्दः अस्ति मुखमिव। मुखमिव यदा मुख्यम् इत्यर्थे अयं प्रयोगः भवति। मुख्यः मुख्यः इत्यर्थे मुखमिव प्रधानमिति तत्र मुख्यम् इति मुखमिव मुख्यम् इति प्रयोगः भवति। वयं वदामः मुख्यम् इति शब्दः प्रधानम् इत्यर्थे प्रयोगः मुखमिव इति मुखं शरीरे प्रधानं मुखं प्रधानं तद्वद् अस्ति इति कृत्वा मुख्यम् इति वयं गौणमुख्ययोर्मुख्ये कार्यसम्प्रत्ययः इति परिभाषा अस्ति। यदा गौणमुख्ययोर्मुख्ये कार्यसम्प्रत्ययः इति परिभाषायाः पठनकाले तत्र अस्ति तत्र लिखितमस्ति मुखमिव प्रधानम् इति कृत्वा मुख्यम् इति तत्र उल्लेखः कृतः अस्ति। भवन्तः द्रष्टुं शक्नुवन्ति परिभाष्येन्दुशेखरे। तर्हि मुखशब्दात् यप्रत्ययः मुखशब्दात् यप्रत्ययं भूत्वा यप्रत्ययः भूत्वा मुखाय तत्र मुख्य इति शब्दः भवति। तदनन्तरं पुनः अग्रिमः एतदस्ति जघनशब्दः। जघनशब्दः किञ्चित् जघन्य इति प्रयोगः भवति। तद् किञ्चित् निन्दार्थकशब्दः अस्ति। जघन्यवृत्ति इत्यादिकं वदति तद् किञ्चित् जघनमिव इति तत्र जघनमिव घृणितम् इत्यर्थे तत्र प्रयोगः भवति। जघनमिव इति यदा यदा जघन्यवृत्ति इति किञ्चित् किञ्चित् किं वदामः असमीचीनव्यवहारः इत्यादि जघन्यवृत्ति इति तत्र प्रयोगः भवति। जघनमिव इत्यर्थे जघनमिव इति जघन्य इति शब्दः। अग्र्यः इति शब्दः अग्रम् इव प्रधानम् इत्यर्थे अग्र्यः अग्र्यः इति प्रधानम् इत्यर्थे अग्रम् इव इति अग्र्यः। पुनः एते सर्वे शब्दाः शरण्यः इति शब्दः अस्ति। शरणमिव शरण्यः। महोदय ओ महोदय वदतु। तत्र शरण्य इति नाम अस्ति कस्याः? नाम नास्ति। यदा सर्वं पश्यतु नाम तु कोऽपि कस्यापि नाम किमपि भवितुमर्हति वा इति न भवितुम् अर्हति। नाम्ना तत्र एवं नास्ति। तत्र किमस्ति शरणसदृशः शरणसदृशः इत्यर्थे शरण्यः इति प्रयोगः। शरणम् इव शब्दस्य एतावान् अर्थः अस्ति। संज्ञार्थे इति तथा उल्लेखः नास्ति। संज्ञार्थः इति उल्लेखः नास्ति। नामानि स्थापयन्ति। अहं तद् अहं जानामि। तद् भवत्याः प्रश्नं दृष्ट्वा एव कार्यम् अवगतं मया। भवत्याः प्रश्नः मया अवगतः। जनाः नामानि स्थापयन्ति। नामानि स्थापयन्ति। शरण्या इति नाम स्थापयन्ति। इत्युक्ते स शरणमिव स्यात्। शरणस्य कृते पात्रं स्यात्। शरणं दातुं शक्नोति इति नामानि उत्तमानि नामानि स्थापयन्ति। अग्रे जीवने प्रेरणानिमित्तं स्थापयन्ति। यद् योग्यं तत्र चिन्ता नास्ति। अनन्तरं नामकरणस्य नियमाः किञ्चित् भिन्नाः भवन्ति। तद् भिन्नम्। अस्तु तद् जनाः सर्वनामानि स्थापयन्ति। अस्तु किमस्ति तावदेव अस्ति वक्तव्यमिति मन्ये। एकनिमिषं मनोरमाया केचन वदन्ति तत्र या नास्ति यत् प्रत्ययः भवति इति। तत्र मनोरमायाम् एका लघुचर्चा अस्ति। यत् इति तु अपपाठः इति मनोरमाकारः तस्य निषेधं करोति। अर्थात् तत्र यत् प्रत्ययस्य स्थाने यत् प्रत्ययः अस्ति इति केषाञ्चन मतं। परन्तु मनोरमाकारः तद् अपपाठः इति निरासं करोति। तैत्तिरीये मुख्यो भवति इत्यादौ मुख्यशब्दस्य आद्युदात्तत्वदर्शनात्। तत्र तिप् अस्ति चेत् तत्र किं भवति स्वरितं भवति। तिप् स्वरितम् इति किमपि नियमः अस्ति खलु। परन्तु तथा न दृश्यते। कारण यत् भवति चेत् तित् भवति। अर्थात् तत्र तकारः इत् भवति। तकारः इत् भवति चेत् स्वरभेदः भवति। तथा न दृश्यते। अनन्तरं तेन कारणेन तत्र यत् नास्ति यप्रत्ययः एव अस्ति इति मनोरमाकारस्य मतं। केवलम् एक लघुविषयः। तदनन्तरं द्रव्यं च भव्ये
इति अग्रिमं सूत्रम्। द्रव्यं च भव्ये, भव्यार्थे द्रव्यम् इति शब्दः भवति। किञ्चित् एतत् वयं कदापि न श्रुतपूर्वः शब्दः। द्रव्यं च भव्ये इति अस्ति। द्रव्यम् अयं ब्राह्मणः। भव्ये अभिधेये, तत्र भव्ये अभिधेये तत्र यः इति अनुवर्तते, यः प्रत्ययविधायकं सूत्रं। भव्ये अभिधेये द्रव्यशब्दः निपात्यते। निपातितः शब्दः वस्तुतः यः प्रत्ययः अनुवर्तते चेदपि वस्तुतः निपातितः शब्दः कथमस्ति? भव्यम् इत्यर्थे द्रव्यशब्दः निपात्यते। अर्थात् अयं भव्यः इत्यर्थे द्रव्यः इति प्रयोगः भवति। भव्यः अयं पश्यतु, द्रव्यम् अयं ब्राह्मणः इति प्रयोगः। द्रव्यम् अयं ब्राह्मणः इत्युक्ते एषः ब्राह्मणः बहु उत्तमः अस्ति इत्यर्थः। तस्मिन् अर्थे द्रव्यम् इति शब्दस्य प्रयोगः क्रियते, निपातितः शब्दः। यदा द्रु इति शब्दात्, तत्र द्रु इति शब्दात् तस्य निपातनं भवति। द्रु इति शब्दः, द्रु शब्दात् तत्र भव्य इत्यर्थे स्वरूपमेवमस्ति। द्रु शब्दः, द्रु शब्दात् तत्र किं भवति? तत्र द्रु शब्दात् इवार्थवृत्तेः यः प्रत्ययः निपात्यते भव्ये उपमेये गम्ये इति सूत्रार्थः। पश्यतु, द्रु शब्दात् इवार्थवृत्तेः यः प्रत्ययः निपात्यते भव्ये उपमेये गम्ये। भव्यः आत्मवान् इत्यर्थः। तर्हि तत्र एवमस्ति, अभिप्रेता भव्य इति अभिप्रेतानाम् अर्थानां पात्रभूतः इति वृत्तिः। अभिप्रेतानाम् अर्थानाम्, अत्र तु अन्धानाम् इति किमपि लिखितमस्ति, परन्तु अभिप्रेतानाम् अर्थानां पात्रभूतः इति तस्य वृत्तिः भवति। द्रुः इति वृक्षः, द्रुः इति वृक्षः सः यथा पुष्पफलादिभाक् भवति एवं अभिमतफलपात्रभूतः इत्यर्थः। द्रव्यमिति शब्दस्य कथं सः शब्दः युक्तः इति विषये किञ्चित् विवरणं करोति। तर्हि सः शब्दः द्रव्यमिति शब्दः, तस्य निष्पत्तिः कुतः? द्रु इति शब्दः। तर्हि द्रु अनन्तरं भव्य, एतयोः सम्बन्धः कः? तर्हि द्रु इति वृक्षः। यदा वृक्षः किं करोति? पुष्पफलादिकं ददाति। एवमेव तद्वत् अभिप्रेतफलपात्रभूतः इति तादृशः कश्चन, यदा वयं यदि इच्छामः तद् सः करोति, ददाति, तादृश उत्तमव्यवहारं करोति इत्यर्थे द्रुः इव अस्ति इति वयं पश्यतु। एतादृशप्रयोगाः, वृक्षपर्यायप्रयोगाः लोके अपि कुर्वन्ति। यदा यदा कश्चन पुरुषः, सः एकग्रामे निवसति, सः सर्वेषां सहायकः भवति इति चिन्तयतु। तर्हि वयं वदामः, अरे सः सर्वेषां कृते वटवृक्षः इव अस्ति इति वयं वदामः। कथं वटवृक्षः इव? किमर्थमिति, सः सर्वविधकार्येषु तस्य सहायं भवति इत्यर्थः। तादृशप्रयोगाः सन्ति, भाषायामपि तादृशप्रयोगाः सन्ति। न सन्ति इति न, संस्कृते तु अधिकप्रयोगं वयं न कुर्मः इति वयं न जानीमः। तर्हि द्रुः इव इत्यर्थे वस्तुतः द्रव्यम् इति अर्थः कः? वृक्षः इव अस्ति इत्युक्ते सः वृक्षः निर्विकारः अस्ति इति तथा कः कोऽपि अर्थः नास्ति। वृक्षः अस्ति इत्युक्ते तस्य आशयः सः बहूनां फलपात्रभूतः इत्यर्थः तस्य। तदा बहूनां कृते बहु उपकारादिकं करोति इति तस्मिन् अर्थे तत्र प्रयोगः भवति। तर्हि द्रु शब्दात् यत् प्रत्ययः, यः प्रत्ययः, तत्र द्रुया ओर्गुणः इति गुणः भवति, ध्रुवो भवति, अवादेशः भवति, तदनन्तरं द्रव्य इति शब्दः भवति। द्रव्यम् इति शब्दः निपातनं द्रु या
और गुणः इति गुणः द्रोया पुनः वान्तोयि प्रत्यये इति या अस्ति खलु वान्तोयि प्रत्यये इति अवादेशः भवति द्रव्यम् इति रूपं भवति। अस्तु कुशाग्राच्छः इति अग्रिमं सूत्रम्। कुशाग्राच्छः कुशाग्रात् छः इति द्विपदं सूत्रम्। कुशाग्रात् छः इति द्विपदं सूत्रम्। कुशाग्रः इति द्विपदं सूत्रम्। इव इवे इत्येव इवे इवे इत्यर्थ उपमानार्थे इवे इत्यर्थम् एव कुशाग्रवत् सूक्ष्मः इत्यर्थे कुशाग्र शब्दस्य प्रयोगः भवति। तत्र एवमस्ति कुशाग्र शब्दात् इवार्थे छ प्रत्ययः स्यात् इत्यर्थः। छ प्रत्ययः स्यात्। कुशाग्र शब्दात् इवार्थे छ प्रत्ययः स्यात्। छ प्रत्ययस्य ईय आदेशः भवति। छ प्रत्ययस्य ईय आदेशः भवति। ईय आदेशः भवति। कुशाग्र छ कुशाग्र शब्दात् छ प्रत्ययः। कुशाग्र शब्दस्य कथं भवति यदा कुशाग्रभागः अस्ति खलु तीक्ष्णं भवति। कुशस्य अग्रभागः बहु सूक्ष्मं भवति तीक्ष्णं भवति। तादृशबुद्धिमान् इत्यर्थे कुशाग्रबुद्धि इति वयं वदामः। कुशाग्रबुद्धि इति प्रयोगः अस्ति। कुशाग्रबुद्धि इति तीक्ष्णबुद्धि इत्यर्थः। तत्र कुशाग्रबुद्धि इति शब्दस्य कुशाग्र्या इति प्रयोगः भवति। कुशाग्रम् इव कुशाग्रम् इव कुशाग्रम् इव इत्यर्थे कुशाग्र शब्दात् छ प्रत्ययः भवति। छ प्रत्यये सति ईय आदेशः भवति। कुशाग्र ईय यस्येति चैत्याकारलोपः कुशाग्र ईय कुशाग्रीय टाप् प्रत्ययः भवति। कुशाग्रीया इति स्त्रीलिंग शब्दः तत्र दत्तः अस्ति। कुशाग्रमिव कुशाग्रमिव कुशाग्रीया बुद्धिः कुशाग्रीया बुद्धिः इति प्रयोगः भवति। कुशाग्रीया बुद्धिः। अग्रिमं सूत्रं समासात् च तद्विषयात् इति अग्रिमं सूत्रम्। समासात् च तद्विषयात् इति इवार्थविषयात् समासात् छः स्यात् इत्यर्थः। इवार्थविषयात् समासात् इति अर्थात् इवार्थविषयक समासात् यत्र समासः भवति तस्मादपि छ प्रत्ययः भवति इत्यर्थः। यदा उदाहरणं काकतालीयः इति शब्दः। काकतालीयः काकतालीय शब्दः अस्ति। काकतालीयन्यायः इति एकः न्यायमपि अस्ति। काकतालीयन्यायः इत्युक्ते तत्र एवम् उच्यते कश्चन यदा कस्यचित् शिरसि तालफलं पतितम् इति वदति तथा केचन वदन्ति काकः कुत्रचित् तालवृक्षस्य अधः आगत्य उपविष्टः तस्मिन्नेव समये तालवृक्षात् फलं पतितं तर्हि तस्य काकस्य उपरि पतितं काकः मृतः। तद् सर्वं किं तस्य आशयः अविचारितरूपेण यत्किमपि जातम् इत्यर्थे काकतालीयन्यायः भवति। अथवा किं योगायोगेन इति वयं वदामः। योगायोग इति शब्दः अस्ति। योगायोग
योगायोगः अस्ति। सर्वदा सर्वदा काकः आगत्य उपविशति चेत् तालफलं पतनीयम् इति नास्ति। कदाचित् एकवारं पतति तेन एवं भवति, तत्र तथा भवति। तत्र तस्मात् तदा काकतालीय इति शब्दः भवति। तत्र काक एवं तालफलसंयोगः तद्वद् इत्यर्थे देवदत्तस्य वधः। काकतालीयो देवदत्तस्य वधः। काकतालीयो देवदत्तस्य वधः इत्युक्ते काकागमनमिव तालपतनमिव, यदा तस्मिन् अर्थे काकतालशब्दः समस्तशब्दः भवति। तस्मात् तत्र कः च प्रत्ययः भवति चेत् काकतालीय इति भवति। तत्र एवमस्ति, देवदत्तस्य वधः अपि एवं योग केनापि कारणेन जातं। यदा तालफलसंयोगेन तद्वद् एवम् एतस्यापि कस्य देवदत्तस्यापि मरणम् अभवत्, वधः जातः। तद् केनापि अर्थात् एवं तस्य सः मरणीयः इति कदाचित् न स्यात्। तत्र लिखितमस्ति एतत् सर्वं। काकतालीयो देवदत्तस्य वधः। पश्यतु, काकः एतत् सर्वं विवरणमस्ति। काकः कश्चित् अकस्मात् तालवृक्षस्य मूलं गतः, तालपतनात् मृतः। मूलं गतो उपविष्टः, तालफलपतनात् तालफलपतनेन तद् सः मृतः। तथैव कश्चित् देवदत्तः अकस्मात् निर्जनप्रदेशे क्वचित् गतः, चोरेण हतः। चोरेण हतः। तत्र इदं वाक्यं प्रवृत्तम्। एतादृश अर्थम् एतादृश सन्दर्भे इदं वाक्यं। किं वाक्यं? काकतालीयो देवदत्तस्य वधः इति। तस्मिन् सन्दर्भे इदं वाक्यं। कोऽपि वदति, अरे देवदत्तस्य वधः कथम् अभवत्? उत्तरं तस्य उत्तररूपेण वदति, अरे काकतालीयो देवदत्तस्य वधः इत्युक्ते तद् अभवत् तावदेव। तदेव कश्चित् देवदत्तः अकस्मात् निर्जनप्रदेशे क्वचित् गतः, चोरेण हतः। तत्र इदं वाक्यं प्रवृत्तम्। अत्र समासार्थगतं सादृश्यं, प्रत्ययार्थगतम् अन्यसादृश्यं च भासते। उभयमपि अस्ति। तत्र किमस्ति? काकागमनम् इव, तत्र तदनन्तरं पुनः तालपतनम् इव इति उभयमपि अस्ति। तद्विषयात् इति तत्र इवार्थे तत्र समासः भवति। यदा काकागमनम् इव इत्यर्थः, तदनन्तरं पुनः तालपतनम् इव अस्ति। एतयोः द्वयोः एक इवार्थः अस्ति काकतालः, तर्हि तस्मिन् अर्थे तत्र एक इवार्थे तत्र समस्तशब्दः भवति काकतालः इति। तर्हि प्रथमं काकतालः इव, तदनन्तरं पुनः तत् काकताल इव इत्यर्थे काकतालम् इति। काकतालम् इव, तर्हि तदर्थं काकतालम् इव। पश्यतु, पूर्वमपि तत्र उपमानमस्ति। काकागमनम् इव तालपतनम् इव काकतालः। तदनन्तरं पुनः तस्य उपमानरूपेण वयं स्वीकुर्मः चेत् काकतालम् इव इत्यर्थे काकतालीय यत् कार्यं जातं, तत्र काकतालशब्दात् पुनः छ प्रत्ययः भवति। तर्हि काकतालीय न्याय इति भवति। काकतालमिव यः न्यायं भवति, काकतालीय इति प्रयोगः तत्र भवति। तदेव तत्र इह काकतालसमागम सदृश चोरसमागम इति समासार्थः। पश्यतु, तत्र समासार्थः दत्तः। कथं? काकतालसमागम सदृशः। काकतालसमागम सदृशः, काकस्य तालस्य च समागमः यदा तादृशः चोरसमागमः इति समासार्थः। तत्प्रयुक्तः काकमरणसदृशः, अर्थात् तत्र काकमरणं जातं, तत् सादृश्यं दर्शयति अत्र। तदेव तत्प्रयुक्तः काकमरणसदृशः प्रत्ययार्थः इति। तस्मिन् अर्थे काकतालीय इति, काकतालीय इति भवति।
पुनः अपरमपि एकम् उदाहरणमस्ति अजाकृपाणीयः इति अपरमेकमपि अस्ति अजाकृपाणीयः इति एकं यदा पश्यतु एक अजा गच्छति स्म उपरि कुत्रचित् एक कृपाणः स्थापितः आसीत् खड्गः स्थापितः आसीत् अजा तस्य अधः आगता ततः गच्छति स्म तेन कारणेन योगायोगेन किं जातं स कृपाणः पतितः अजामृता तस्य उपरि पतिता अजामृता तर्हि तद् भवति तदपि समानार्थे अस्ति काकतालीये इव एव अजागृपणन्यायः इति वदति अजागृपणन्यायः इत्युक्ते एवमेव अस्ति अजा तत्रापि योगायोगेन सर्वदा अजा गच्छति चेत् कृपाणः पतति इति नास्ति एकवारम् अभवत् तावदेव तर्हि तत्रापि एवमेवं भवति कृपाणपतन तत्र पश्यतु मनोरमायां विवरणमस्ति तस्मिन् विषये अत्र पश्यतु अजागमनमिव कृपाणपतनमिव अजाकृपणं तदिव अजाकृपाणीयः इति प्रयोगः एवं तदपि देवदत्तवधः चोरकृतः इति प्रत्ययार्थः तत्रापि अजाकृपण समागम सदृशः अजागमन इव अजागमनमिव कृपाणपतनमिव अजाकृपाणं तदिव अजाकृपाणीयः अजाकृपाण समागम सदृशः देवदत्त चोर समागमः समासार्थः कृपाणपतन प्रयुक्त अजामरण सदृशः देवदत्तवधः चोरकृतः इति प्रत्ययार्थः भवति प्रत्ययार्थः स्पष्टः कथं कृपाण पतन प्रयुक्त अजामरण सदृशः कृपाणपतनेन प्रयुक्त अजामरण तत्सदृशः इति अर्थे तत्र प्रत्ययः भवति तस्मिन् अर्थे प्रत्ययः भवति प्रत्ययस्य अर्थः कथं भवति तत्र एतत् महत्वपूर्णं वाक्यं कृपाणपतन प्रयुक्त अजामरण सदृशः देवदत्तवधः चोरकृतः इति प्रत्ययार्थः चोरः एवं देवदत्तस्य रक्षां कृत्वा उपविश्य तदा मारितः इति किमपि नास्ति तत्र आगतः देवदत्तः चोरः अपि आगतः कदाचित् तस्य रक्षणप्रयत्ने सः स्वयम् आत्मरक्षणाय प्रयत्ने सः देवदत्तस्य वधं कृतवान् स्यात् योगायोगेन जातम् इत्यर्थः तद् तं भावं दर्शयितुम् एतादृशप्रयोगाः भवन्ति काकतालीयन्यायः अजाकृपाणन्यायः इत्यादि एतादृश न्यायानां प्रयोगः भवति अजाकृपाणीयः इति न्यायः अजाकृपाणीयः अस्तु तत्र अजाकृपाणीयः अतर्कित उपनत इति फलितः अर्थः अतर्कितमासीत् पूर्वं तर्कः न कृतः आसीत् पूर्वज्ञानं नास्ति तदा तादृशं यद् जायते तदेव तत्र दर्शयति तस्य आशयः एवमस्ति प्लान्ड कार्यक्रमः नास्ति प्लान्ड प्रोग्राम इति नास्ति इत्यर्थः एवं जातं योगायोगे आशयः अवगतः स्यात् अग्रे गच्छामः शर्करादिभ्यो अन्न इति अग्रिमं सूत्रं शर्करादिभ्यो अन्न शर्करादिगणः अस्ति शर्करादिगणे ये शब्दाः भवन्ति शर्करा कपालिका कपाटिका कपिष्टिका पुंडरीक शतपत्र इत्यादि शब्दाः लोमन् गोलोमन् गोपुच्छ इत्यादि शब्दाः भवन्ति एतेभ्यः शब्देभ्यः किम् असमानः अर्थः चलति समानः अर्थः तत्र इवार्थः भवति इवार्थे शर्करादिगणपठित शब्देभ्यः तत्र इवार्थे कः प्रत्ययः भवति अण् प्रत्ययः भवति इत्यर्थः इवे इति अनुवर्तते
उपमानार्थः एव विषयः। इवे इति तदर्थमेव शर्करादि प्रातिपदिकेभ्यः इवार्थे अण् प्रत्ययः स्यात् इति सूत्रार्थः। शर्करादिगणपठितेभ्यः शर्करादिगणपठितेभ्यः शब्देभ्यः कस्मिन् इवार्थे अण् प्रत्ययः स्यात्। स्पष्टं। शर्करेव शार्करम् इति अस्ति। शर्करेव शार्करम् यदा शर्करा इव इत्यर्थे शर्करा इव शार्करं। शर्करा इति किं भवति? शर्करा इति गुडं भवति। शर्करा इति गुडम् अपि भवति। शर्करा इति शिलाखण्डाः अपि भवन्ति। शर्कराः इति शिलाखण्डाः अपि शर्कराः इति उच्यन्ते। तर्हि कोऽपि अर्थः तत्र भवितुमर्हति। तादृशं कठिनं तादृशं शर्करा अथवा तादृशं मधुरम् इत्यर्थे। यदा भवन्तः यदि शर्करा इति गुडम् इत्यर्थं स्वीकरोति शर्करा इत्यस्य, तर्हि यदा वयं गुडमिति गुडमिति न वस्तुतः भिन्नभिन्नार्थे भिन्नभिन्नस्थाने भिन्नभिन्नार्थे प्रयोगः भवति। संस्कृते तु शर्करा इति वयं वदामः। तत्र इदानीं तु शुगर्, तस्य कृते शर्करा इति शब्दस्य प्रयोगं वयं कुर्मः। केरळेषु तत्र मलयाळभाषायां शर्करा इत्युक्ते गुडम् इत्यर्थः। तेन कारणेन अहं वारं वारं शर्करा गुडम् इति वदन् आसम्। तद् मम अभ्यासः। तत्र शुगर् इत्यस्य शर्करा इति वदति, क्षम्यतां, गुडम् इत्यस्य शर्करा इति वदति। शर्करायाः कृते भिन्नः शब्दः अस्ति। तर्हि परन्तु संस्कृतेन तु शर्करा इत्युक्ते शुगर् इत्यर्थे प्रयुज्यते। तर्हि यदि तस्मिन् अर्थे वयं स्वीकुर्मः तर्हि किं साकर् इत्यर्थे वयं स्वीकुर्मः तर्हि मधुरम् इति तस्य उपमानं भवति। यदि अन्यथा पाषाणविषये वयं स्वीकुर्मः, तादृशार्थं स्वीकुर्मः चेत् कठिनं कठोरम् इत्यर्थे वयं तत् स्वीकर्तुं शक्नुमः। भवतां मनसि कस्मिन् अर्थे अस्ति तस्य उपरि तस्य अर्थः भवति, तावदेव यदा उपमानं भवति। अस्तु। तर्हि शार्करम् इति भवति तत्र प्रयोगः। स्वार्थिकप्रकरणे तत्र शर्करा इति शब्दः अस्ति, शर्करा इव। तर्हि शर्करा इव अस्ति चेत् तद्वद् लिङ्गवचनानि अपेक्षितानि इति वयं पूर्वम् उक्तवन्तः। अत्र लिङ्गवचनानि प्रकृतिवत् भवति इति उक्तं। परन्तु अत्र शर्करा इति स्त्रीलिङ्गशब्दः अस्ति। शर्करा इति स्त्रीलिङ्गशब्दः अस्ति चेत् कथं शार्करम् इति नपुंसकलिङ्गे प्रयोगः जातः इति एकः विषयः अस्ति अत्र। कारण वयं स्वार्थिकप्रकरणस्य आरम्भे उक्तवन्तः अत्र प्रकृतिवत् भवति, लिङ्गवचनानि प्रकृतिवत् भवति इति वयम् आदौ चर्चां कृतवन्तः। तर्हि तदनुसारं शर्करा इति स्त्रीलिङ्गशब्दः। तर्हि ततः स्त्रीलिङ्गशब्देन भाव्यं तत्र पदं तथा नास्ति दृश्यते, नपुंसकलिङ्गं दृश्यते। तर्हि तस्मिन् विषये वदति स्वार्थिकाः प्रकृतितः लिङ्गवचनानि अतिवर्तन्ते इति। कुत्रचित् विशेषप्रयोगः भवति इत्यर्थः। तत्र कुत्रचित् क्वचित् स्वार्थिकाः प्रत्ययाः लिङ्गवचनानि अतिवर्तन्ते इति नियमानुसारं तत्र कदाचित् विशेषानुसारी अपि कारण एतत् सर्वं विशेषणानि, कारण उपमानमस्ति, सर्वाणि विशेषणानि। तर्हि विशेषानुसारमपि कुत्रचित् लिङ्गवचनानि भवन्ति इति तस्य आशयः। विशेषमिव भवति। यदा शार्करम् इति कस्यचित् नपुंसकलिङ्गस्य विशेषणं स्यात्, तेन कारणेन तत्र विशेषवत् कुत्रचित् भवति इत्यर्थः। विशेषं नपुंसकलिङ्गमस्ति चेत् अस्य विशेषणशब्दस्यापि नपुंसकलिङ्गत्वं शर्करम् इति। अग्रे अङ्गुल्यादिभ्यष्ठक् अङ्गुलयादिभ्यः ठक् इति प्रत्ययः भवति। इवे इत्यर्थः। अङ्गुली, भरुज, बभ्रु, वल्गु, पण्डर, मण्डल, षष्कुली,
हरि कपि मुनि रुह खल उदश्वित् गोणी उरस् कुलिश एते शब्दाः अस्मिन् गणे भवन्ति अङ्गुल्यादिगणः। तर्हि अङ्गुल्यादिगणपठितशब्देभ्यः किं भवति? अङ्गुल्यादिगणपठितशब्देभ्यः इवार्थे ठक् प्रत्ययः स्यात् इत्यर्थः। ठक् प्रत्ययः स्यात् इत्यर्थः। ठक् प्रत्ययः भवति चेत् ठक् प्रत्ययस्य इक आदेशः भवति। इक आदेशः भवति, आदिवृद्धि भवति। अङ्गुलि शब्दः अङ्गुलि इव इत्यर्थे अङ्गुलि शब्दात् किं भवति? तत्र ठक् प्रत्ययः भवति, इक आदेशः भवति। आङ्गुलिक इति शब्दः भवति। आङ्गुलिकः अङ्गुली इव इत्यर्थे आङ्गुलिकः आदिवृद्धि इति च। भरुज इव इत्यर्थे भारुजेव। भारुज शब्दस्य वस्तुतः भरुजा इव, भरुजा शब्दस्य अर्थ तत्र भरुजा शब्दः इति किं भवति? भरुजा इति ईगल् इति पक्षिविशेषः अस्ति खलु। ईगल् तस्य भवन्तः किं वदन्ति? तत्र तस्य तादृश इव किं वदति? गीदड् इति वदति खलु। गीदड् इति वदति। तस्य तद्वत् भवति इति। अन्यथा तत्र अपरः अपि अस्ति, धान्यविशेषः अपि अर्थः अस्ति। यदा भुजा हुआ ज्वार् इत्यर्थेपि भनुजा इति प्रयोगः अस्ति। भरुजा इव, तर्हि तादृशमिव भरुजा इव इत्यर्थे भरुजा शब्दात् ठक् प्रत्ययः भवति। भरुजा शब्दात् ठक् प्रत्ययः। अत्रापि विशेषस्य लिङ्गवचनानुसारम् अत्रापि तद्भवति भरुजा ठक्। तर्हि किं रूपम् अस्ति तत्र? भारुजिकः इति प्रयोगः। एकशालायाः ठज् अन्यतरस्याम् इति अग्रिमं सूत्रम्। एकशालायाः ठज् अन्यतरस्याम्, तत्र एकशालायाः ठज् अन्यतरस्याम् इति। एकशाला इति शब्दः, एकशाला शब्दात् एकशाला इति प्रातिपदिकात् इवार्थे विकल्पेन ठच् प्रत्ययः भवति इति। विकल्पेन ठच् प्रत्ययः भवति अन्यतरस्याम् इति प्रयोगेण तत्र ठक् प्रत्ययः अपि भवितुम् अर्हति। ठक् प्रत्ययस्य संग्राहकं भवति सः। ठक् प्रत्ययः अपि भवति। पक्षे ठक्। एकशाला इत्युक्ते छोटा कमरा, लघु प्रकोष्ठः। एकशाला गृहम्। यदा एक छोटा से कमरा जितना रहता है उतना तादृश एक लघु प्रकोष्ठः तादृश आकारस्य गृहम् इत्यर्थः। एक लघु प्रकोष्ठः भवति न, तादृश आकारः गृहम् इत्यर्थे एकशालिकः इति प्रयोगः भवति। एकशाला इव इत्यर्थे एकशाला शब्दात् ठच् प्रत्ययः भवति चेत् इक आदेशः भूत्वा एकशालिकः इति प्रयोगः भवति। एकशालिकः आदिवृद्धिः न भवति। यदि ठक् प्रत्ययः भवति ठक् पक्षे, ठक् प्रत्यये तु तत्र कित् अस्ति, ककारः इत्यस्ति, तेन कारणेन आदिवृद्धिः भवति। ऐकशालिकः इति रूपं भवति। ऐकशालिकः इति रूपं। ठच् प्रत्ययः भवति चेत् एकशालिकः, ठक् प्रत्ययः भवति चेत् ऐकशालिकः इति रूपद्वयं तत्र अस्ति। अन्यतरस्यां ग्रहणम् अनन्तरठकः समुच्चयार्थमिति भावः। ठच् वा इत्येव सुवचम्। वस्तुतः ठच् वा इति करणीयं सुवचम् आसीत् इति आचार्यस्य मतम्। कस्य? मनोरमाकारः वदति
एकशालायाष्टच् अन्यतरस्यामिति दीर्घसूत्रस्य आवश्यकता नास्ति। एकशालायाः टच् वा इति उक्तं चेत् सुलभमासीत् इति मनोरमाकारस्य मतं। मनोरमाकारः तस्य तदेव तत्र उच्यते। टच् वा इत्येव तत्र पश्यतु, अत्र पश्यतु, टच् वा इति टच् इत्येव सुवचम् इति तत्र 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 मुद्रणदोषः अस्ति। पुनरपि टच् वा इति वक्तव्यम्। टच् वा इति तस्मिन् अर्थे कर्कलोहितादीकक् इति अस्ति। एतदपि कृत्वा वयम् अत्र तिष्ठामः। कर्कलोहितादीकक्, कर्कशब्दः कर्कलोहितात्, कर्कलोहितात् इति तत्र कर्कः इति लोहितः इति शब्दद्वयं, कर्कशब्दः लोहितशब्दः, एताभ्याम् इवार्थे ईकक् इति प्रत्ययः भवति। ईकक् प्रत्ययः भवति। ईकक् प्रत्यये ईक इति अवशिष्यते। ईक इति अवशिष्यते ककारस्य संज्ञा। कर्क इत्यस्य शुक्लवर्णः अश्वः इत्यर्थः। कर्कः इति शुक्लो अश्वः इति। कर्कः इति भिन्न अर्थे अस्ति। कर्क इति यदा तत्र कर्कटकं कर्क इति वदामः। कर्क इति एकः जन्तुविशेषः अस्ति खलु। लघु एवं किं वदति तत् कर्करोगः इति, तस्मादेव कैन्सर् इत्यस्य कर्करोगः भवति। तद् आमां सत्यं तथा अस्ति। अत्र कर्कशब्दस्य भिन्नः अर्थः। कर्कः नाम शुक्लः अश्वः इत्यर्थः। श्वेतवर्णस्य अश्वः इत्यर्थः। स इव तादृशः, स इव इति कार्कीकः इति रूपं भवति। कार्कीकः इत्युक्ते तादृशमूल्यवान् इत्यर्थः। शुक्लवर्णस्य अश्वस्य मूल्यम् अधिकं, तर्हि तादृशमूल्यवान् इत्यर्थे कार्कीकः इति प्रयोगः। कार्कीकः कर्कशब्दः, कर्कशब्दात् ईकक्, कर्क ईक अधिवृद्धि कार्कीक। लौहितीकः स्फटिकः, रक्तवर्णस्यैव लौहितीकः, लोहित इव स्फटिकः। कारण स्फटिकः तु शुभ्रवर्णः भवति सर्वदा, परन्तु कुत्रचित् यदा जपाकुसुमस्य पार्श्वे स्थापयति चेत् तस्य वर्णः लोहितवर्णः भवति। तर्हि तादृशः स्फटिकः इत्यर्थः। लोहितः इव स्फटिकः, लोहितः इव इत्यर्थे लोहितः इव स्फटिकः, रक्तवर्णः इव स्फटिकः। तर्हि तत्र लौहितीकः स्फटिकः इति प्रयोगः। लौहितीकः लोहित ईकक् आदिवृद्धि लौहित ईकक् यस्येति च इति अकारलोपः लौहितीक इति प्रयोगः भवति। लौहितीक इति प्रयोगः। वयमत्र तिष्ठामः इदानीम्।